नमः श्री यतिराजाय विवेकानंद सूरये सच्चित्सुख स्वरूपाय स्वामिने श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्रीशङ्करानन्द गुरुपादाम्बुजन्मने सविलासमहामोह ग्राहग्रासैककर्मणे। अस्तु आरम्भं कुर्मः। पूर्वस्मिन् पाठे अस्माभिः पञ्चविंशश्लोकपर्यन्तम् अध्ययनं कृतं। तत्र असद्ब्रह्मेति चेद्वेद स्वयमेव भवेदसत् अतोऽस्य मा भूद्वेद्यत्वं स्वसत्त्वं त्वभ्युपेयताम् इति अस्य श्लोकस्य अर्थः उक्तः। इतः परं क्रमेण आत्मनः स्वप्रकाशत्वं निरूपयितुं ग्रन्थकारः प्रवर्तते। यतः पूर्वम् अयमर्थः उक्तः सर्वस्यापि आत्मभूतं ब्रह्म आत्मा च सर्वेषामपि संशय विपर्यय अविषयतया सिद्धः। तेन कोऽपि ब्रह्मणः सत्त्वं निराकर्तुं न शक्नोति। कश्चित् ब्रह्म असत् इति मन्यते तर्हि असन्नेव स भवति, सः स्वस्यैव असत्त्वं कथयति। ब्रह्म यदि असदिति मन्यते तर्हि तेन स्वस्यैव असत्त्वं निराकृतं स्यात् इति अयमर्थः उक्तः। तर्हि तस्य ब्रह्मणः प्रकाशः कथं ब्रह्मलोके प्रतीतिविषयो भवति इत्येतत् प्रश्नपूर्वकं पृच्छन् स्वप्रकाशत्वपर्यन्तं नयति ग्रन्थकारः। व्याख्याने इदानीम् आत्मनः स्वप्रकाशत्वं वक्तुकामः तस्य वेद्यत्वाभावे कीदृक् स्वरूपम् इति प्रश्नम् उत्थापयति। आत्मनः स्वप्रकाशत्वं वक्तुकामः, आत्मा स्वप्रकाशः इत्ययम् अर्थः ग्रन्थकारेण वक्तव्यः अस्ति। तत् अग्रे तत्रैव पश्यामः। इदानीम् एतावत् ज्ञातव्यम्, आत्मनः प्रकाशार्थं प्रकाशकान्तरं नापेक्षितम्। यथा लोके घटस्य प्रकाशार्थं दीपः अपेक्षितः, दीपस्य प्रकाशार्थम् अन्यत् किमपि नापेक्षितम्। तद्वदेव तस्य भासा सर्वमिदं विभाति इत्यादि श्रुत्युक्तरीत्या आत्मा स्वयमेव भासते, भासकान्तरं विनापि स्वयमेव भासते, अतः स्वप्रकाशः इति ग्रन्थकारेण वक्तव्यमस्ति। तदर्थं प्रश्नम् उत्थापयति, आत्मनः वेद्यत्वाभावे वेदनस्य ज्ञानस्य विषयो न भवति ब्रह्म। तर्हि वेदनस्य विषयः न भवति चेत् तस्य स्वरूपं कीदृशम्, वेद्यत्वाभावे कीदृक् स्वरूपम् इति प्रश्नम् उत्थापयति। कीदृक् तर्हि इति चेत् पृच्छेत्, ईदृक्ता नास्ति तत्र हि, यदनीदृक् अतादृक् च तत्स्वरूपं विनिश्चिनु। अत्र कीदृक् तर्हि इति चेत् पृच्छेत्
यदि शिष्यः एवं पृच्छेत् आत्मा कीदृशः कीदृशः आत्मा वेद्यो न भवति तर्हि कीदृशः इति यदि पृच्छति तदा समाधानम् एवं भवति ईदृक्ता नास्ति तत्र हि तत्र तस्मिन् ब्रह्मणि ईदृक्ता नास्ति ईदृशत्वं नास्ति ईदृक् ईदृशः इति अर्थः समानः ईदृक् ईदृशो ईदृशः अथवा ईदृशः ईदृशौ ईदृशा आत्मनि ईदृक्त्वं नास्ति ईदृक्ता अथवा तादृक्ता इत्यस्य कोऽर्थः इति स्वयमेव अग्रिमश्लोके ग्रन्थकारः कथयति यदि आत्मा कीदृशः कीदृक् आत्मा इति प्रश्नः भवति तर्हि ईदृक् इति वा ईदृशः इति वा तत्र उत्तरं नास्ति अतः आत्मनः ईदृक्त्वादिना केनचित् रूपेण वैशिष्ट्याङ्गीकारे तेनैव रूपेण वेद्यत्वं स्यात् तदनङ्गीकारे शून्यत्वम् इति सत्यम् ईदृक्ताद्यङ्गीकारे तथैव वेद्यत्वं तत्तु नाङ्गीक्रियते इत्याह ईदृक् इति अयमर्थः व्याख्याने अयमभिप्रायः आत्मनः ईदृक्त्वादिना केनचित् रूपेण वैशिष्ट्य अङ्गीकारे तेनैव रूपेण वेद्यत्वं स्यात् कीदृक्ता ईदृक्ता इति आत्मनि नास्ति आत्मा ईदृशः इति वक्तुं न शक्यते कुतः न शक्यते यथा लोके इयं गोः लक्षणमुच्यते गन्धवती पृथिवी पृथिव्याः लक्षणमुच्यते तत्र कश्चित् धर्मः अवश्यं गवि वा पृथिव्यां वा भवति एवं सर्वेषु वस्तुषु भवति कश्चित् धर्मः तेन धर्मेण असाधारणधर्मः तेन धर्मेण तत्तद्वस्तु लक्षयितुं शक्यं किन्तु तदा किम् आपतति वेद्यत्वम् आयाति तेन रूपेण तत्तद्वस्तु वेद्यं गन्धवत्वेन रूपेण पृथिवी वेद्या सास्नादिमत्वेन रूपेण गौः वेद्या इति वेद्यत्वं यत्र वर्तते तत्र ईदृक्ता इति वक्तुं शक्यते ईदृग् वर्तते गौ सास्नादिमति गौः इत्येवं वक्तुं शक्यते किन्तु वेद्यत्वं नास्ति चेत् तर्हि ईदृक्ता अथवा ईदृक्त्वम् अपि नास्ति इत्येव आयाति तदनङ्गीकारे शून्यत्वं तदा सः प्रष्टा एवं मन्येत ईदृक्त्वं नास्ति चेत् तर्हि शून्यमेव स्यात् ब्रह्म नास्त्येव असत् तदा तदनङ्गीकारे शून्यत्वमिति सति ईदृक्ताद्यङ्गीकारे तथैव वेद्यत्वं तत्तु न अङ्गीक्रियते आत्मनः वेद्यत्वं कदा आयाति ईदृक्त्वाद्यङ्गीकारे तदेव न अङ्गीक्रियते तर्हि वेद्यत्वमपि नास्ति एवं स्थितिः तत्र ईदृक्त्वं यदि नोच्यते तर्हि शून्यत्वं तदर्थम् आत्मनः ब्रह्मणः सत्त्वं वक्तव्यं तदा तु कश्चित् धर्मः वक्तव्यः भवति तदा तेनैव धर्मेण सह वेद्यो भवति इति उभयताभिः अत्र दोषः आयाति इति अस्यां स्थितौ ग्रन्थकारः वदति वेद्यत्व अङ्गीकारे खलु ईदृक्त्वं वेद्यत्वं कदा आयाति ईदृक्त्वाङ्गीकारे ईदृक्त्वमेव नाङ्गीकुर्मः ईदृक्ता नास्ति तत्र हि इत्युक्तम् उपलक्षणमेतत् तादृक्त्वस्यापि ईदृशः भावः ईदृक्त्वं तादृशः भावः तादृक्त्वं एञ्च ईदृक्त्वं वा तादृक्त्वं वा कस्य भवति पूर्वं दृष्टान्तः उक्तः पुरतः यः वस्तु प्रतीयते प्रत्यक्षादिप्रमाणेन सिद्ध्यति तत्र अयम् ईदृक् इति वक्तुं शक्यम् यत्तु परोक्षं वस्तु तत् तादृक् इति वक्तुं शक्यम् परोक्षमिति कारणेन सः न भासते एवञ्च यत् परोक्षं तत्र तादृक् तत् तादृक् भवति परोक्षे वस्तुनि तादृक्त्वं वेद्ये वस्तुनि ईदृक्त्वं ब्रह्म न परोक्षम् अतः तादृक्त्वं नास्ति ब्रह्म न वेद्यम् अतः ईदृक्त्वं नास्ति तथा च
उभयमपि नास्ति, परोक्षत्वमपि नास्ति, वेद्यत्वमपि नास्ति। इदमेव स्वप्रकाशत्वम् इति वक्तुम् अयम् उपक्रमः। उभयाभावमेव आह यदनीदृक् इति। यदनीदृक् तथादृक् च तत्स्वरूपं विनिश्चिनु। त्वम् एवं विनिश्चिनु, एवं निश्चयं कुरु। किमिति? यत्स्वरूपं न ईदृक् भवति, न अतादृक् भवति, न तादृक् भवति। अनीदृक् अतादृक्, न ईदृक् अनीदृक्, न तादृक् अतादृक्। यत्र ईदृक्त्वं नास्ति, तादृक्त्वमपि नास्ति, तदेव स्वरूपं ब्रह्मणः स्वरूपम् इति निश्चिनो, निश्चयं कुरु। न हि प्रतिज्ञामात्रेण अर्थसिद्धिः इत्याशङ्क्य ईदृक् तादृक् शब्दयोः अर्थम् अभिदधानः तदवाच्यत्वम् उपपादयति अक्षाणाम् इति। अर्थात् ब्रह्मणः ईदृक्त्वं नास्ति, तादृक्त्वं नास्ति इति प्रतिज्ञामात्रं क्रियते चेत् तावता अर्थो न सिद्धः भवति, स उपपादनीयं। कुतः ब्रह्मणि ईदृक्त्वं नास्ति, कुतः ब्रह्मणि तादृक्त्वं नास्ति, तदुपपादनीयम्। तदर्थम् ईदृक् तादृक् शब्दयोः अर्थम् अभिदधान। तयोः शब्दयोः, ईदृक् इति शब्दस्य तादृक् इति शब्दस्य च अर्थं कथयन् तदवाच्यत्वं ताभ्यां शब्दाभ्यां ब्रह्मवाच्यं भवति इति वक्तुम् अयं श्लोकः आरब्धः। अक्षाणां विषयस्त्वीदृक् परोक्षस्तादृगुच्यते। विषयी न नाक्षविषयः स्वत्वान्नास्य परोक्षता। अस्य अयमर्थः व्याख्यानमे पठामः। अक्षाणाम् इति प्रत्यक्षस्यैव घटादेः ईदृक् शब्दवाच्यत्वं दृष्टम्। ईदृक् इति लोके कुत्र प्रयुज्यते शब्दः? यत् प्रत्यक्षं वस्तु प्रत्यक्षज्ञानस्य विषयो भवति, वेद्यो भवति, तत्र ईदृक्, अयं घटः ईदृक् वर्तते इति ईदृक् शब्दः प्रयुज्यते वेदनस्य विषये। परोक्षस्यैव धर्मादेः तादृक् शब्दवाच्यत्वं। तादृक् इति शब्दः कुत्र प्रयुज्यते? यत् परोक्षं तत्र तादृक् इति वा तादृशम् इति वा प्रयुज्यते। तर्हि ब्रह्मणि ईदृक्त्वं नास्ति, तादृक्त्वं नास्ति इत्यस्य कः अभिप्रायः? प्रत्यक्षज्ञानविषयत्वं नास्ति, ईदृक्त्वं नास्ति, परोक्षत्वं नास्ति, तादृक्त्वमपि नास्ति। एञ्च परोक्षत्वं नास्ति इति वक्तुं तादृक्त्वं नास्ति इत्युक्तम्। ज्ञानविषयत्वं नास्ति इति वक्तुं ईदृक्त्वं नास्ति इत्युक्तम्। तथा च द्रष्टुरात्मनस्तु इन्द्रियज्ञानविषयत्वाभावात् न ईदृक्त्वम्। ईदृक्त्वम्, आत्मा ईदृक् न भवति, ईदृक्त्वं नास्ति आत्मनि। कुतः? द्रष्टुः आत्मनः, आत्मा तु द्रष्टा, द्रष्टृत्वादेव सः दर्शनस्य विषयो न भवति। यद्यदृश्यं तदेव दर्शनस्य विषयः। यथा घटः, घटः दर्शनस्य विषयो भवति, यतः देवदत्तः इति अन्यः तत्र द्रष्टा वर्तते। एवम् आत्मभिन्नं सर्वमपि वस्तु दृश्यं भवति, तदपेक्षया अन्यः आत्मा द्रष्टा अस्ति, आत्मा तु स्वयं द्रष्टा। तर्हि कथं सः दृश्यकोटौ अन्तर्भवेत्? इदं पूर्वमपि उक्तं। यदि आत्मापि दृश्यः स्यात् तर्हि द्रष्टा कः? तस्मात् द्रष्टुः अन्यस्य अभावात्, तथैव दर्शनक्रियायां यत् कर्म तस्यैव कर्तृत्वम् अपि न सम्भवति इति कारणात् आत्मा न दर्शनस्य विषयः। द्रष्टुरात्मनस्तु इन्द्रियजन्यज्ञानविषयत्वाभावात् न ईदृक्त्वम्। एवञ्च ईदृक्त्वं नास्ति, ज्ञानविषयत्वं नास्ति, वेद्यत्वं नास्ति। तर्हि तादृक्त्वं नास्ति इत्यस्य कोऽर्थः? सत्त्वेनैव परोक्षत्वाभावात्। परोक्षोऽपि न भवति आत्मा। कुतः? सर्वो हि आत्मास्तित्वं प्रत्येति। पूर्वमुक्तं सर्वोऽपि आत्मानं प्रत्येति। अहम् अस्मि इति सर्वोऽपि लोके आत्मानं जानाति।
अतः कदापि परोक्षो न भवति। परोक्षत्वं नास्ति, तादृक्त्वं नास्ति, ज्ञानविषयत्वं नास्ति, ईदृक्त्वं नास्ति। अतः यदनीदृक् अतादृक् च तदेव स्वरूपं ब्रह्मणः, तदेव स्वप्रकाशत्वम्। विषयी नाक्ष विषयः उत्तरार्थम्। विषयी आत्मा द्रष्टा न अक्ष विषयः। अक्षाणां विषयः अक्ष विषयः। अक्षन्नाम इन्द्रियम्, एवञ्च आत्मा इन्द्रियविषयो न भवति। अतएव मुण्डकोपनिषदि न चक्षुषा पश्यति नापि वाचा नान्यैर्देवैस्तपसा कर्मणा वा केनापि इन्द्रियेण आत्मा न दृश्यते। केनोपनिषद्यपि अस्मिन्नेव अर्थे यच्चक्षुषा न पश्यति यच्छ्रोत्रेण न शृणोति इत्यादिना अयमर्थः उक्तः। अग्रे तर्हि शून्यमिति द्वितीयं पक्षं फलदर्शनव्याजेन परिहरति। यदि ज्ञानविषयत्वं नास्ति तर्हि तन्नास्ति, यन्न ज्ञायते तन्नास्ति इति काचित् व्याप्तिरासीत् पूर्वपक्षिणः। अतः तं पक्षं निराकर्तुं वदति। तर्हि शून्यमिति द्वितीयं पक्षं फलदर्शनव्याजेन परिहरति। फलदर्शनव्याजेन इत्यस्य अर्थः अत्रैव श्लोकार्थे स्फुटीभविष्यति। अवेद्योऽप्यपरोक्षोतः स्वप्रकाशो भवत्ययं सत्यं ज्ञानमनन्तं चेत्यस्तीह ब्रह्मलक्षणम्। अत्र प्रथमतः किं नाम स्वप्रकाशत्वम् इति ज्ञातव्यम्। यद्यपि ईषदिव अयमर्थः पूर्वेषु पाठेषु उक्त एव, तथापि लक्षणं स्फुटतया वक्तव्यं। किं नाम स्वप्रकाशत्वम् इति चेत् अवेद्यत्वे सति अपरोक्षज्ञानविषयत्वम्। इतोपि तत्र परिष्कारः वर्तते। अवेद्यत्वे सति अपरोक्षव्यवहारविषयत्वयोग्यत्वम् इति पर्यन्तं गन्तव्यं भवति। एतावत् प्रथमतः स्वीकुर्मः। अवेद्यत्वे सति अपरोक्षव्यवहारविषयत्वम्, एतदेव स्वप्रकाशत्वम्। अस्यापि कोऽर्थः पूर्वम् असकृदिदम् आगतम्। आत्मा अपरोक्षः भवति, अपरोक्षज्ञानविषयो न भवति चेदपि अपरोक्षो भवति। अपरोक्षज्ञानस्य विषयो न भवति तथापि अपरोक्षः। अतः न परोक्षः अपरोक्षः, परोक्षः न भवति इति कारणेन अपरोक्षत्वं तस्य वर्तते। अपरोक्षज्ञानविषयत्वमपि नास्ति, वेद्यत्वमपि नास्ति। एवञ्च अपरोक्षज्ञानविषयत्वं नास्ति, वेद्यत्वं नास्ति, अवेद्यत्वम् अस्ति। अनन्तरं न परोक्षः आत्मा, अतः अपरोक्षव्यवहारविषयत्वं तदपि आत्मनि वर्तते। इतोपि अत्र एकं लौकिकं दृष्टान्तं स्वीकृत्य पश्यामः। क्वचित् प्रकोष्ठे घटः अस्ति। सः घटः अस्ति न वा इति कथं ज्ञायते? महान् अन्धकारः वर्तते। तदानीं सः घटः अस्ति न वा इति ज्ञातुं दीपः अपेक्षितः। दीपे सति दीपेन घटः प्रकाशितो भवति, तेन घटः अस्ति इति वा नास्ति इति वा व्यवहारो भवति। एवं दीपभिन्नेषु इयं कथा। यदि दीप एव अस्ति अथवा नास्ति इति ज्ञातव्यं, तदा तत् ज्ञातुं दीपान्तरं नापेक्षितम्। दीपः अस्ति चेत् स्वयमेव प्रकाशते, अस्ति नास्ति इति व्यवहारः जात एव। अन्येन प्रकाश्यं तद्वस्तु भवेत्, तदानीमेव तत् ज्ञातं भवति इति न। एवञ्च यद्वस्तु प्रकृते घटादिवत् प्रत्यक्षज्ञानस्य विषयो न भवति तथापि न परोक्षः। पूर्वं कश्चन दृष्टान्तः ग्रन्थकारेण उक्तः। अन्यस्मिन् वस्तुनि माधुर्यं नास्ति, माधुर्यार्थं वस्तुन्तरम् अपेक्षितम् इति वर्तते। यद्यपि तथापि शर्करायां वा गुडे वा अन्यस्मिन् मधुरे वस्तुनि तत्र तु स्वयमेव माधुर्यं वर्तते इति कारणेन पुनस्तत्र माधुर्यस्य आधानं नापेक्षितम्।
यथा वा दीपे स्वयमेव प्रकाशः वर्तते तर्हि अन्यस्य प्रकाशस्य अपेक्षा नास्ति तद्वदेव आत्मा स्वयमेव यस्मात् प्रत्यक्षः अपरोक्षः अतः अपरोक्षज्ञानविषयत्वं तस्य नापेक्षितम् घटादिकं वस्तु तत् स्वयमेव अपरोक्षं न भवति जडत्वात् तत्र अन्यत् ज्ञानविषयो भूत्वा सः प्रकाशते आत्मा स्वयमेव प्रकाशते घटादिविषयस्तु ज्ञानान्तरस्य विषयः भूत्वा प्रकाशते घटः जडः आत्मा चेतनः एवञ्च जडः सर्वोऽपि परप्रकाश्यः अथवा अस्वप्रकाशः चेतनः आत्मा तु स्वप्रकाशः एवं भावः आत्मा चेतनत्वात् स्वप्रकाशः घटादिविषयाः जडत्वात् परप्रकाश्याः इत्येवम् अत्र विभागः व्याख्यानं पश्यामः इन्द्रियजन्यज्ञानविषयत्वाभावेऽपि अपरोक्षत्वात् स्वप्रकाश इत्यर्थः अवेद्योऽप्यपरोक्षोऽतः स्वप्रकाशो भवत्ययम् इति वर्तते मूले तस्य अयमर्थः आत्मा अवेद्यः इन्द्रियजन्यज्ञानविषयो न भवति तथापि अपरोक्षः परोक्षो न भवति अतः इदं स्वप्रकाशः आत्मा स्वप्रकाशः कुतः इन्द्रियजन्यज्ञानविषयो न भवति तथापि अपरोक्षः अत्रायं प्रयोगः इदमेव अनुमानद्वारा दर्शयन्ति व्याख्यानकाराः आत्मा स्वप्रकाशः इति प्रतिज्ञा सम्मित्कर्मतामन्तरेण अपरोक्षत्वात् संवेदनवत् हेतुः कः सम्मित्कर्मतामन्तरेण अपरोक्षत्वात् अन्तरेण विना सम्मित्कर्मत्वं विनैव अपरोक्षः भवति सम्मित्कर्मत्वं नाम वेद्यत्वं पूर्वमुक्तं तत् सम्मित्कर्मत्वं विना सम्मिदः वेदनस्य कर्म न भवति विषयो न भवति एवञ्च वेद्यं न भवति सम्मित्कर्मतां विनैव प्रकाशते अपरोक्षत्वं वर्तते ज्ञानान्तरस्य विषयो न भवति तथापि प्रकाशते एवञ्च अत्र व्याप्तिः कथं सम्मित्कर्मतामन्तरेण यदपरोक्षं तत् स्वप्रकाशं कोऽत्र दृष्टान्तः संवेदनवत् संवेदनमेव दृष्टान्तः संवेदनं नाम ज्ञानं ज्ञानं स्वप्रकाशं ज्ञानान्तरस्य विषयो भूत्वा ज्ञानं न प्रकाशते किन्तु स्वयमेव प्रकाशते स्वयमेव तत्र अपरोक्षत्वम् अस्ति परोक्षत्वं नास्ति अवेद्यत्वमपि अस्ति अर्थात् ज्ञानान्तरस्य विषयोऽपि न भवति इति ज्ञाने ज्ञानस्य ज्ञानस्वरूप एव आत्मा अतः ज्ञानस्य स्वप्रकाशत्वं तदात्मनोऽपि अवश्यं वर्तते यत् संवेदनं ज्ञानं यथा स्वप्रकाशं तथैव ज्ञानस्वरूपः आत्मापि स्वप्रकाशः अत्र एवं शङ्का न च विशेषणासिद्धो हेतुः अत्र हेतौ अंशद्वयं वर्तते सम्मित्कर्मतामन्तरेण इति एकम् अपरोक्षत्वादिति अपरम् तत्र सम्मित्कर्म कर्मताराहित्यं विशेषणम् अपरोक्षत्वमिति विशेष्यं तत्र विशेषणं भवति सम्मित्कर्मताराहित्यं सम्मित्कर्मत्वं नास्ति ज्ञानविषयत्वं नास्ति इत्यर्थः एतत् कथं सिद्धम् इति प्रश्नः आत्मा सम्मित्कर्म न भवति इति कथं ज्ञायते इति चेत् आत्मनः सम्मित्कर्मत्वे कर्मकर्तृभावविरोधप्रसङ्गात् आत्मा सम्मित्कर्म न भवति तथा सति अनिष्टापत्तिः का सा अनिष्टापत्तिः एकस्मिन् कर्मकर्तृभावविरोधप्रसङ्गात् एकमेव वस्तु कर्मापि भवति कर्तृ अपि भवति इति न भवति पूर्वमपि अयमर्थः विवृतः देवदत्तः फलं भक्षयति भक्षणक्रियायां कर्म वर्तते फलं देवदत्तः घटं पश्यति दर्शनक्रियायां कर्म भवति घटः
देवदत्तः कर्ता घटः कर्म, देवदत्तः कर्ता फलं कर्म इत्येवं कर्तृकर्मणोः सर्वत्रापि भेदः भवत्येव क्रियायाम्। स्वतन्त्रः कर्ता कर्तुरीप्सिततमं कर्म। एवं स्थिते आत्मा यदि संवित् कर्म भवति इत्युच्यते तर्हि संवित् कर्ता अन्यः नास्ति। आत्मैव संविदः कर्ता अर्थात् द्रष्टा। आत्मैव द्रष्टा इत्यतः अन्यस्य द्रष्टुरभावात् द्रष्टृभूत एव आत्मा दृश्यः भवति इति वक्तव्यम्। घटस्य तु इयं स्थितिः नास्ति। घटस्य तु दृश्यत्वे तदपेक्षया अन्यः आत्मा देवदत्तः द्रष्टा वर्तते। आत्मा तु यदि दृश्यः इत्युच्यते तर्हि द्रष्टुः अन्यस्य अभावात् स एव द्रष्टा इति वक्तव्यं। यः दृश्यभूतः स एव आत्मा द्रष्टा। इदं तु द्रष्टृत्वं दृश्यत्वं कर्तृत्वं कर्मत्वम् एतदुभयम् एकस्मिन् न सम्भवति। अतः अवश्यम् आत्मनः दर्शनकर्मत्वम् अथवा वेद्यत्वं नास्ति इति वक्तव्यम्। अग्रे स्वस्वरूपेण कर्तृत्वं विशिष्टरूपेण कर्मत्वम् इत्यविरोध इति चेत् एवं शङ्कते पूर्वपक्षी। एकस्यापि इदम् उभयं सम्भवति, कर्तृत्वं कर्मत्वं च। कथं? रूपभेदात्। कथं रूपभेदः? स्वस्वरूपेण कर्तृत्वं केवलः आत्मा सः दर्शनक्रियायां कर्ता, विशिष्टरूपेण कर्मत्वं दर्शनक्रियायां विषयः भवति खलु। दर्शनक्रिया वैशिष्ट्यम् आत्मनि तदा आयाति। तदा दर्शनकर्म वैशिष्ट्येन दर्शनकर्म विशिष्टत्वेन रूपेण आत्मा कर्म, अनन्तरं केवलः आत्मा कर्ता इति एकस्यापि वक्तुं शक्यते खलु उभयमपि। इति चेत् तथा न। एतादृशं तु एतादृशः रूपभेदः वस्तुतः भेदसाधको न भवति। यथा देवदत्तः एक एव वर्तते, तदानीं द्वौ स्तः इति वक्तुं शक्यते इति कश्चित् वदति। कथं? देवदत्तस्य कश्चित् पुत्रः वर्तते, देवदत्तस्य कश्चित् पितापि वर्तते। देवदत्तस्य पुत्रः चैत्रः, देवदत्तस्य पिता मैत्रः। तर्हि एवं कश्चन वदेत् चैत्रस्य पिता वर्तते एकः, मैत्रस्य पुत्रः वर्तते द्वितीयः। तथा च अत्र द्वौ स्तः, अस्य पुत्रत्वेन तस्य पितृत्वेन। एवं तु न सम्भवति। देवदत्तस्य एक एव। अतः एतादृशः रूपभेदः भेदं न साधयति। एवं चेत् अन्यं स्थलान्तरं दर्शयति। गमनक्रियायामपि एकस्यैव स्वरूपेण कर्तृत्वं विशिष्टरूपेण कर्मत्वम् इत्येति प्रसङ्गात्। तर्हि गमनक्रियायामपि एवं वक्तुं शक्यते खलु। यथा दर्शनम् अथवा ज्ञानमिति एका क्रिया, तद्वदेव गमनमिति काचित् क्रिया। देवदत्तः गच्छति, किं कर्म? देवदत्त एव कर्म। कथं कर्म भवति? कर्ता खलु। देवदत्तत्वेन रूपेण कर्तृत्वं, गमनक्रिया विशिष्टत्वेन कर्मत्वम् इति वदामः। एवं सर्वत्रापि वक्तुं शक्यते, एवमुच्यते चेत्। किन्तु तत्र एतादृशशब्दप्रयोगमात्रेण वस्तुस्वरूपे भेदः नायाति। न च साधनविकलो दृष्टान्तः संवेदनवत् इति दृष्टान्तः दत्तः। ज्ञानकर्मत्वं ज्ञानविषयत्वं विनापि ज्ञानं यथा प्रकाशते तथैव आत्मा इति अत्र ज्ञानं दृष्टान्तरूपेण उक्तम्। तत्रैव शङ्कते पूर्वपक्षी। ज्ञानम् इति यः दृष्टान्तः दत्तः तत्रैव इदं नास्ति। ज्ञान अविषयत्वं नास्ति, ज्ञान अकर्मत्वं नास्ति। तदा उच्यते तथा न संवेदनस्य संवेदनान्तरापेक्षायाम् अनवस्थानाम् इति। तदा उच्यते यदि संवेदनम् अपि अन्यस्य संवेदनस्य कर्म भवति, ज्ञानं ज्ञानान्तरस्य विषयः यदि भवति, तर्हि यदिदं द्वितीयं ज्ञानम् आगतम् अस्य ज्ञानस्यापि पुनः प्रकाशः कथम् इत्युक्तौ ज्ञानान्तरं वक्तव्यम्।
ज्ञानं स्वयं न प्रकाशते ज्ञानान्तरेण प्रकाश्यते तर्हि तदपि ज्ञानान्तरं ज्ञानमेव खलु तदपि न स्वप्रकाशम् अतः तस्य ज्ञानान्तरस्य प्रकाशार्थम् अन्यज्ञानं वक्तव्यम् तदपि पुनः ज्ञानमेव तदपि न स्वप्रकाशम् तर्हि तस्यापि ज्ञानस्य प्रकाशार्थं ज्ञानान्तरं वक्तव्यम् इत्येवम् अनवस्था प्रसक्तः तस्मात् ज्ञानस्य ज्ञानान्तरेण ज्ञेयत्वम् असम्भवति तत्र पुनः शङ्कते तर्कमते घटो घटज्ञानेन भासते घटज्ञानम् अनुव्यवसायेन इति संवेदनवत् स्वप्रकाशे दृष्टान्तः साधनविकल इति चेत् न्यायमतम् आदाय शङ्कते न्यायमते ज्ञानं न स्वप्रकाशम् ते एवं वदन्ति प्रथमतः विषयेन्द्रियसन्निकर्षेण अर्थात् घटः चक्षुः अनयोः सन्निकर्षे सति घटज्ञानं जायते तत् घटज्ञानं घटं प्रकाशयति घटः घटज्ञानेन प्रकाश्यते यदुत्पन्नं घटज्ञानं तत् केन प्रकाश्यते इति चेत् तत् अन्येन ज्ञानेन प्रकाश्यते तस्यैव नाम अनुव्यवसायः यः ज्ञानस्यापि प्रकाशः प्रथमतः यदुत्पद्यते ज्ञानं तस्य व्यवसायः इति नाम इन्द्रियार्थसन्निकर्षे सति जायमानं घटादिविषयकं ज्ञानं तदेव व्यवसायः अनन्तरं जायमानं ज्ञानम् अनुव्यवसायः स कीदृशो भवति द्वितीयं ज्ञानं तत् प्रथमोत्पन्नं ज्ञानं विषयीकरोति प्रकाशयति घटविषयकं ज्ञानं व्यवसायः घटज्ञानविषयकं ज्ञानं तु अनुव्यवसायः व्यवसायः विषयं प्रकाशयति अनुव्यवसायस्तु व्यवसायरूपं ज्ञानं प्रकाशयति इति अत्र एवं क्रमः तैरुक्तः तर्कमते घटो घटज्ञानेन भासते घटज्ञानम् अनुव्यवसायेन इति संवेदनवत् स्वप्रकाशे दृष्टान्तः साधनविकलः अतः संवेदनवत् इदानीं संवेदनं नाम घटज्ञानं घटज्ञानम् अनुव्यवसायेन खलु प्रकाश्यते तथा च घटज्ञानमपि न स्वप्रकाशं तदनुव्यवसायेन प्रकाश्यते इति तार्किकाः वदन्ति तर्हि तद् घटज्ञानम् अथवा संवेदनं स्वप्रकाशमिति दृष्टान्ते दातुं न शक्यते दृष्टान्तसिद्धश्चेत् दृष्टान्ते विद्यमानः धर्मः दाष्टान्तिकेऽपि वर्तते इति कारणेन दृष्टान्ते यथा साध्यं वर्तते तथैव दाष्टान्तिकेऽपि वर्तेत यथा महानसे धूमः अस्ति तथैव महानसे पर्वतेऽपि धूमः अस्ति अतः यथा महानसो वह्निमान् तथैव पर्वतोऽपि वह्निमान् तथा चायं तस्मात् तथा उपनयः निगमनमित्युच्यते तथा चायं यथा महानसः धूमवान् तथैव पर्वतोऽपि धूमवान् इत्युपनयः अतः यथा महानसे वह्निरस्ति तथैव पर्वतेऽपि वह्निरस्ति इति सिद्ध्यति पर्वतो वह्निमान् दृष्टान्तसिद्धश्चेत् तर्हि दाष्टान्तिकोऽपि साधयितुं शक्यते दृष्टान्त एव सिद्धः खलु ज्ञानस्य स्वप्रकाशत्वमेव नास्ति अतः ज्ञानवत् इति आत्मनि दाष्टान्तिके कथं स्वप्रकाशत्वं साध्येत इति शङ्का तदा सिद्धान्ति वदति तथा न ज्ञानस्य ज्ञानान्तरेण भासन अभावात् ज्ञानस्य ज्ञानान्तरेण भासनाभावात् न साधनविकल अर्थात् प्रागुक्तरीत्या ज्ञानस्य ज्ञानान्तरेण प्रकाश्यत्वाङ्गीकारे अनवस्था अवश्यम् आयाति कथम् आयाति इदानीं दर्शितम् घटः घटज्ञानेन प्रकाश्यते घटज्ञानम् अनुव्यवसायेन प्रकाश्यते तर्हि अनुव्यवसायरूपं तज्ज्ञानं केन प्रकाश्यते तस्यापि ज्ञानत्वात् अन्यज्ञानं तस्य प्रकाशकं वक्तव्यं तत्रापि पुनः प्रश्नो भवति अनुव्यवसायप्रकाशकं यज्ञानं तदपि ज्ञानत्वात् ज्ञानान्तरेण प्रकाश्यते तदपि ज्ञानं ज्ञानान्तरेण इत्येवं
अनवस्था प्रसंगा तथा अनुवक्तव्यम्। अतः न साधन विकल अर्थात दृष्टान्तेति हेतुः अस्ति। हेतुः कः? सम्मित कर्मत्व राहित्य अर्थात अवेद्यत्व। तस्माद् यथा ज्ञानम् अवेद्यम् एवं ज्ञानस्वरूपः आत्मापि अवेद्यः। ननु आत्मनः स्वप्रकाशत्वेन सिद्धत्वेपि ब्रह्मलक्षणाभावात् न ब्रह्मत्वसिद्धिः इत्याशङ्क्य। अस्तु आत्मा स्वप्रकाशः इत्यङ्गीकुर्मः, तावतापि आत्मा स्वप्रकाशः एकत्र, आत्मभिन्नं ब्रह्म तदन्यत्। आत्मा ज्ञातो भवति, ब्रह्म तु ज्ञातं न भवति। पूर्वमतिदुक्तं खलु किमिति? वेदान्ताः किमर्थं प्रवृत्ताः सन्ति इति चेत् केवलम् आत्मस्वरूपनिरूपणार्थं न, अथवा केवलं ब्रह्मस्वरूपनिरूपणार्थमपि न। किमर्थं तर्हि वेदान्तानां प्रवृत्तिः? जीवब्रह्मणोः ऐक्यनिरूपणाय। अतः विषयो जीवब्रह्मैक्यं शुद्धचैतन्यं प्रमेयं तत्रैव वेदान्तानां तात्पर्यात् इति वेदान्तसारे उक्तम्। तथा च आत्मस्वरूपबोधनमात्रं न वेदान्तशास्त्रस्य विषयः। वेदान्ताः केवलम् आत्मस्वरूपबोधनार्थं न प्रवृत्ताः। तर्हि किं बोधयन्ति इति चेत् तस्य आत्मनः ब्रह्मत्वं बोधयन्ति। पञ्चकोशपरित्यागी सति आत्मा ब्रह्मैव भवति इति वक्तव्यमस्ति। तस्मात् आत्मा अन्यः ब्रह्म अन्यत्, ब्रह्म भिन्नतया आत्मा ज्ञातव्यः, ब्रह्म भिन्नः आत्मा स्वप्रकाशः इति न। योऽयं स्वप्रकाशः आत्मा चिदात्मा ज्ञानस्वरूपः आत्मा सः ब्रह्मैव। चिदात्मा जीवः ब्रह्मैव चिदात्मत्वादेव। अतः नास्ति ज्ञान आत्मब्रह्मणोर्भेदः। तस्मात् यद् ब्रह्मलक्षणं तत् जीवस्यापि वर्तते, तेन जीवस्य ब्रह्मत्वं ज्ञातुं शक्यम्। तर्हि किं ब्रह्मलक्षणम् इति चेत् तल्लक्षणं तत्र योजयति सत्यमिति। मूले सत्यं ज्ञानमनन्तं चेत् यस्तीह ब्रह्मलक्षणम् इति वर्तते। एतावता किं साधितमासीत्? आत्मा स्वप्रकाशः इति। ब्रह्मापि ज्ञानस्वरूपं तत् स्वप्रकाशम्। आत्मा स्वप्रकाशः, ब्रह्म ज्ञानस्वरूपं तदपि स्वप्रकाशम्। तर्हि जीवब्रह्मणोरैक्यम् अनेन ज्ञातुं शक्यते। आत्मा ब्रह्मा भिन्नः। कुतः? स्वप्रकाशत्वात्। यत् स्वप्रकाशं तद् ब्रह्म, यथा ज्ञानम्। एवञ्च ज्ञानम् आत्मा ब्रह्म इति एते सर्वेपि न परस्परं भिद्यन्ते। यद् ब्रह्मलक्षणं तदेव जीवस्य ज्ञानस्वरूपं ब्रह्म, तदेव अतएव स्वप्रकाशम्। एवं जीवोऽपि स्वप्रकाशः, सोऽपि ज्ञानस्वरूपः। तथा च जीवब्रह्मणोः ऐक्यम् इत्येतत् श्रुत्या निरूपणीयम्। सत्यं ज्ञानमनन्तं चेत् यस्तीह ब्रह्मलक्षणम्। सत्यं ज्ञानमनन्तं ब्रह्म इति श्रुत्या यद् ब्रह्मणो लक्षणमुक्तं तदात्मनि विद्यत इत्यर्थः। कुत्र इदं लक्षणमागतम् इति चेत् सत्यं ज्ञानमनन्तं ब्रह्म इति तैत्तरीयोपनिषदि द्वितीयायां ब्रह्मवद्यां तत्रैवं प्रसङ्गः। ब्रह्मविदाप्नोति परं, ब्रह्मवित् परम् आप्नोति। ब्रह्मवित् ब्रह्मज्ञानी यः आत्मैव ब्रह्म इति जानाति, अपरोक्षतया ब्रह्मज्ञानं प्राप्तवान्, सः परं स्वस्वरूपभूतं परम् उत्कृष्टं स्वस्वरूपभूतं मोक्षं प्राप्नोति इत्युक्त्वा यदा तत्र जिज्ञासा जाता तर्हि किं तद् ब्रह्म? यस्य वेदनेन यस्य ज्ञानेन मोक्षो भवति तद् ब्रह्म किं? किं लक्षणकं तद् ब्रह्म?
इत्याकाङ्क्षायाम् उच्यते सत्यं ज्ञानमनन्तं ब्रह्म। कथमत्र अन्वयः? अत्र पदानां परस्परं संसृष्टतया एकार्थबोधकत्वं नास्ति, अत्र संसर्गः नास्ति, प्रत्येकमपि एकं वाक्यं। कथं? तत्र वेद्यत्वात् प्रधानं ब्रह्म, त्रीणि वाक्यानि सम्पद्यन्ते, सत्यं ब्रह्म, ज्ञानं ब्रह्म, अनन्तं ब्रह्म। एवञ्च गुणभूतानि इमानि त्रीणि पदानि प्रत्येकमपि इदं ब्रह्मपदेन सम्पद्यते, पदान्तर असंसृष्टं सत्। अतः सत्यं ब्रह्म, ज्ञानं ब्रह्म, अनन्तं ब्रह्म इति तत्र अर्थः उक्तः। स्वयमेव ग्रन्थकारः अस्य अर्थं विवृणोति, तथापि संक्षेपेण वदामश्चेत् सत्यं ब्रह्म। किं नाम सत्यम् इति चेत् अबाध्यं सत्यं, यस्य बाधो नास्ति तत् सत्यम्। यस्य बाधो नास्ति इत्युक्तौ इदानीं बाधो नास्ति अतः तत् सत्यम् इत्यर्थो न। इदानीमपि बाधो न स्यात्, अग्रेपि बाधो न भवेत्, पूर्वमपि बाधः न जातः स्यात्, तथा च त्रिष्वपि कालेषु यस्य बाधो नास्ति त्रिकाल अबाध्यत्वं तदेव सत्यत्वम्। त्रिकाल अबाध्यत्वं तदेव भाष्यकारैः अस्मिन्नेव अर्थे यद्रूपेण यन्निश्चितं तद्रूपं न व्यभिचरति तत्सत्यम्, यद्रूपेण यन्निश्चितं तद्रूपं व्यभिचरति तदनृतम् इत्युच्यते। अस्य अर्थः कः? यथा लोके शुक्तिः रजतम्, अनयोर्मध्ये व्यवहारदृष्ट्या यदा पश्यामः शुक्तौ सत्यत्वं वर्तते, रजते च मिथ्यात्वम् अथवा अनृतत्वम्। तत्र वस्तुगत्या यत्र रजतमेव वर्तते, यथा आपणे यत्र वस्तुगत्या रजतं वर्तते तदा तद्वस्तु पूर्वं रजतत्वेन रूपेण निश्चितम्, अनन्तरं दर्शनकालेपि तथैव रजतत्वेन रूपेण तत् प्रतीतम्, अग्रेपि तद् रजतमेव इति कारणेन नेदं रजतम् इति तस्य बाधो नास्ति। तथा च तत् रजतं तन्नाम आपणस्थं रजतं त्रिकाल अबाध्यं भवति, अतः तत् सत्यम्। एतद्विपरीततया शुक्तौ यदा रजतं दृश्यते तदा सा शुक्तिः आदौ रजतत्वेन रूपेण ज्ञाता, अनन्तरं पश्चात् नेदं रजतं किन्तु शुक्तिरेव इति येन रजतत्वेन रूपेण निश्चितमासीत् तद्रूपं त्यजति, तदेव व्यभिचरति, बाध्यते, अतः तदनृतम् अथवा मिथ्या इति सत्यम् इति पदस्य अबाध्यत्वम् इत्यर्थः एतावता विवृतः। ज्ञानं ब्रह्म, ज्ञानं ज्ञप्तिरवबोधः इति ज्ञानशब्दस्य अर्थः उक्तः। ज्ञानं ब्रह्म, ज्ञाधातुः तत्र भावार्थे ल्युट् प्रत्ययः, तेन यथा ज्ञप्तिः, ज्ञप्तिः इत्यत्रापि ज्ञाधातुः तत्र स्त्रियान्तिम् इति भावे प्रत्ययः, स एव अर्थः ज्ञानशब्दस्यापि। यद्यपि ज्ञानमिति प्रयोगमात्रेण ल्युट् प्रत्ययः अनेकेषु अर्थेषु भवति इति कारणेन जानाति इति ज्ञानम् इति वा, ज्ञायते अनेन इति वा, ज्ञायते अस्मिन् इति वा, इत्येवम् अनेकदा व्युत्पत्तिः शङ्कितुं शक्या। किन्तु सिद्धान्तः कः इति चेत् इतरे अर्थाः न विवक्षिताः, अर्थात् कर्तृत्वं, करणत्वम्, अधिकरणत्वं न, त्रयोप्यर्थाः न विवक्षिताः, किन्तु भावार्थे ज्ञानशब्दः प्रयुक्तः इति ज्ञानं ज्ञप्तिरवबोधः। अनन्तं ब्रह्म इत्यपि वर्तते। यद्यपि ब्रह्मणः स्वरूपलक्षणं यदा उच्यते तदा अनन्तपदस्य उल्लेखः न क्रियते। कुत इत्युक्तौ अनन्तम् इति पदं तु आरोपितम् अन्तवत्वं निराकरोति, न तु किमपि स्वरूपं समर्पयति। तस्मात् अनन्तं ब्रह्म इत्यस्य अयमर्थः अन्तः परिच्छेदः यस्य नास्ति तदनन्तम्, अन्तः परिच्छेदः यस्य नास्ति तदनन्तम् अपरिच्छिन्नम् इत्यर्थः।
परिच्छेदश्च देशतः कालतः वस्तुतश्चेति त्रेधा भवितुम् अर्हति। कथम्? एवं स्वीकुर्मः। घट इति एकं वस्तु। इदं वस्तु पटात् भिद्यते। घटः पटात् भिन्नः। घटः अन्यः, पटः अन्यः। एवञ्च घटस्वरूपं घटं विहाय अन्यत्र नैव वर्तते। पटः न घटस्वरूपः। अतः इदमेव अन्योन्याभावप्रतियोगित्वम् इत्युच्यते। घटः पटो न, एवमेव पटः घटो न। जगति विद्यमानाः सर्वे पदार्थाः आत्मभिन्नाः सर्वेपि उक्तरीत्या परस्परं भिन्नाः भवन्ति। अयमेव वस्तुपरिच्छेदः इत्युच्यते। अयं वस्तुपरिच्छेदः ब्रह्म भिन्नेषु अथवा आत्मभिन्नेषु सर्वत्र भवति। तस्मात् तत्सर्वं परिच्छिन्नम् आत्मा तु अपरिच्छिन्नः, वस्तुतः अपरिच्छिन्नः इति एकम्। द्वितीयम् उच्यते देशतः। देशतः परिच्छेदो नास्ति इत्यस्य को अर्थः? कुत्रापि देशे ब्रह्म नास्ति इति नास्ति। यः कश्चित् देशः भवतु, सर्वगतत्वात् ब्रह्मणः अथवा आत्मनः क्वचिदपि देशे ब्रह्मणः अभावो न भवति। क्वचित् अभावप्रतियोगित्वं ब्रह्मणि नास्ति इत्युच्यते। अत्यन्ताभाव अप्रतियोगित्वम्। क्वचित् देशे कस्यचित् वस्तुनः अभावः वर्तते चेत् तर्हि तद्वस्तु तस्य अभावस्य प्रतियोगी स्यात्। ब्रह्मणः कुत्रापि अभावप्रतियोगित्वं नास्ति। अतः अप्रतियोगी, अत्यन्ताभाव अप्रतियोगिभूतं ब्रह्म तत् देशतः अपरिच्छिन्नम्। एवं कालतः अपि अपरिच्छिन्नं ब्रह्म। कालतः परिच्छेदो नाम कः? कस्मिंश्चित् काले भवति, अनन्तरं न भवति। यथा उत्पन्नः घटः किञ्चित् कालपर्यन्तं तिष्ठति, अनन्तरं नश्यति। अयं कालतः व्यभिचारः, अयमेव कालतः परिच्छेदः इत्युच्यते। अनित्येषु सर्वेषु वस्तुषु अयं परिच्छेदः आयाति। ब्रह्म तु नित्यं। कुतः? न जायते न म्रियते। उत्पत्तिविनाशरहितत्वात् ब्रह्म सर्वदा त्रिष्वपि कालेषु वर्तते एव इति कारणेन कालतः अपरिच्छिन्नं ब्रह्म। देशतः कालतः वस्तुतश्चेति उक्तरीत्या त्रिविधस्यापि परिच्छेदस्य ब्रह्मणि अभावात् ब्रह्म अपरिच्छिन्नं। त्रेधापि परिच्छेदो नास्ति, अपरिच्छिन्नं ब्रह्म इत्यस्मिन् अर्थे अनन्तं ब्रह्म इति शब्दः प्रयुक्तः। अयमर्थः श्रुतौ सत्यं ज्ञानम् अनन्तं ब्रह्म इत्युक्तः। पुनः अस्य अर्थं विस्तरेण स्वयं ग्रन्थकारः अग्रे वर्णयन्ति। तम् अर्थं तत्रैव पश्यामः। अस्तु, इदानीम् एतावत् जातम्, अत्र समापयामः। किमपि भवतां प्रश्नः वर्तते वा? आं महोदय, हा। आत्मा परमात्मा एकः एव, तर्हि परम इति शब्देन भिन्नशब्दः किमर्थं प्रयुक्तः? यदि एकः एव परम आत्मा परमात्मा एकः एव, तर्हि परमात्मा अत्र परम इति संयोज्य किमर्थं भिन्नशब्दः? सम्यक्। अस्य एवं वर्तते समाधानम्। लोके एवमस्ति, आत्मा अर्थात् जीवः संसारी वर्तते। अयम् अल्पज्ञः, अल्पशक्तः। एवञ्च अस्य निकर्षार्थं यद्यदपेक्षितं तत् सर्वम् आत्मनि वर्तते। अर्थात् निकृष्टतया प्रतीयमाने जीवे तादृशधर्माः बहवः सन्ति। अतः लोके जनाः एवं मन्यन्ते, आत्मशब्देन जीवः उच्यते, स च जीवः अनेकदा स्वकर्मफलरूपेण दुःखम् अनुभवन् सर्वत्रापि अल्पं सामर्थ्यम् अस्य
अल्पमेव जानाति अल्पमेव करोति सर्वं तथैव परिच्छिन्नमस्य। परमात्मा तु न तथा, सः सर्वं जानाति सर्वं करोति सर्वज्ञः सर्वकर्ता। तस्मात् तस्य परमात्मनः जीवापेक्षया उत्कृष्टत्वं वर्तते इत्येतदर्थं परमशब्दः निवेशितः। किन्तु वस्तुगत्या विचार्यमाणे परमात्मनः कर्तृत्वं वा अर्थात् जगत्स्रष्टृत्वं परमात्मनः परमार्थदशायां नास्ति। जीवस्यापि परमार्थतो विचार्यमाणे संसारित्वम् अल्पज्ञत्वम् इत्यादिकं नास्ति। अतः अस्मिन् अर्थे जीवो ब्रह्मैव नापरः इत्युच्यते। व्यवहारकाले आत्मा जीवः अनन्तरं परमात्मा ब्रह्म इत्यभिप्रायेण शब्दद्वयं प्रयुज्यते। परमार्थतस्तु एक एव। आम्। हम्म? हम्म। किं पुनः प्रश्नाः सन्ति चेत् पुनः पृच्छन्तु। यथेच्छं श्वः आरभ्य अधिक्येन पृच्छन्तु। भवतां जिज्ञासाः यथामति शमयितुं प्रयत्नं कुर्मः। समापयामः। सः मङ्गलश्लोककथयिता नास्ति इति भाति। अस्ति। ॐ शान्ति शान्ति शान्तिः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्ता शारदा